नमस्ते प्रिय प्रेक्षक अत्र श्रीमदा वेदव्यासेन विरचितायाः भगवद्गीतायाः कर्मयोगमिति तृतीय अध्यायात् समुद्धृतः चतुर्थः श्लोकः अहमत्र पठामि। न कर्मणामनारम्भात् नैष्कर्म्यं पुरुषोऽश्नुते न च सन्न्यसनादेव सिद्धिं समधिगच्छति। अतः श्लोकस्य पदच्छेदः न कर्मणाम् अनारम्भात् नैष्कर्म्यं पुरुषः अश्नुते न च सन्न्यसनाद् एव सिद्धिं समधिगच्छति। अनन्तरं श्लोकस्य अन्वयः कर्मणाम् अनारम्भात् पुरुषः नैष्कर्म्यं न अश्नुते सन्न्यसनाद् एव न समधिगच्छति च। अतः श्लोकस्य सारांशस्य भगवान् कृष्णः अर्जुनं प्रति इत्थम् उवाच। पुरुषाः यज्ञादिकर्मणाम् अनुष्ठानात् ज्ञानं न प्राप्नुवन्ति मनःशुद्धिं विना सन्न्यसनात् मोक्षं न अधिगच्छन्ति च। धन्यवादः।